नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमः महाभ्यः क्षुल्लकेभ्यश्च भो नमो नमः रथेभ्यो रथकारेभ्यश्च भो नमो नमः सेनानेनानिभ्यश्च भो नमो नमः क्षत्रिय संग्रह रथकारेभ्यश्च भो नमो नमः कुलालेभ्यो कर्मारेभ्यश्च भो नमो नमः पुंजिष्ठेभ्यो निषादिभ्यश्च भो नमो नमः यस्मद्भ्यो धन्वकृतेभ्यश्च भो नमः हरः ओम मधुवातारुतायते मधुक्षरन्ते सिन्धवः मादीर्घ सन्तोषते मदनक्त मदसस मधुमक्तादिवं प्रचः मधुदेवरस्ति नप्यतः मधुमानो वनस्पतिर्मधुमागुमास्तु सूर्यः मा दीर्घा भवन्तनं मधुना स्थापयामि मूलमन्त्रेण शुद्धोदकेन स्थापयामि तन्नो मल्लिकार्जुन स्वामी प्रचोदयातं शुद्धोदकं समर्पयामि गन्धद्वारं दुरादृश्यं नेत्रपुष्टं करिष्यणे ऐश्वरेकं सर्वभूतानां तामियोपक्वये श्रियं श्रीगुरुभ्यो नमः गन्धलेपनं समर्पयामि योपां पुष्पं योदां योपां पुष्पं योदा पुष्पवां प्रजवां वसुमान् भवति यायतनं मेदायतनवान् भवति नानाविध परिमलपत्र पुष्पाणि समर्पयामि वनस्पतिरसोपेतो आवाहयामि स्थापयामि पूजां करिष्ये ओम श्री गुरुभ्यो नमः तन्नो देव प्रचोदयातं शुद्धोदकेन स्थापयामि नैवेद्यं सद्रसोपेतं नानाभक्ष समन्वितं दधिक्षीरकृपेतेतं नैवेद्यं प्रदुष्यतां श्री सांबाय नमः नैवेद्यान्तरपोनियं समर्पयामि भोग्यफलसमायुक्तं नागवैलोतरैलुतं कर्पूरचूर्णसंयुक्तं ताम्बूलं मृदुवेतां श्री सांबाय नमः ताम्बूलं समर्पयामि हिरण्यगर्भगर्भस्थं हेमबीजैवावस्वम् अनन्तपुण्यफलसं मदच्छान्तिं प्रयच्छमे शुद्धोदकेन स्थापयामि तन्नो रुद्र प्रचोदयातं शुद्धोदकं समर्पयामि हिरण्यगर्भगर्भस्थं हेमबीजैवावस्वम् अनन्तपुण्यफलसं मदच्छान्तिं प्रयच्छमे सुवर्णदक्षिणां समर्पयामि दक्षिणादिनन्तर कोनियं समर्पयामि आचमनीयं समर्पयामि अर्घ्यं समर्पयामि मुखेन शुद्धोदकेन स्थापयामि तन्नो रुद्र प्रचोदयातं शुद्धोदकेन स्थापयामि प्रकोष्ठपापनाशाय प्रकोष्ठफलसिद्धिं प्रदक्षिणं करोमेश प्रसीद परमेश्वरं शिरसा प्रदक्षिणं करोमि कर्पूरदीपं कर्णावतारं संसारसारं भुजेन्द्रारं सदा वसन्तं हृदयारविन्दे भवं भवामि चैनं नमामि कर्पूरदीपं दर्शयामि आगमार्थं देवानां गमनार्थं दर्श्यतां कुर्यात् घण्टारों भक्तात् देवतास्मानलाञ्छनं घण्टानादं श्रावयामि नमः शिवाय शान्ताय नमः सोमाय शम्भवे नमः शिवाय कल्याणी पतये ते नमो नमः शिरस्राष्टांग नमस्कारं करोमि अरा शंभो महादेवां विरूपाक्ष त्रिलोचनां दया सिंधो दीनबंधो रक्ष रक्ष महेश्वरः माया समुद्रवलितो अनंत कलशाय मामुद्रमहेशानं भक्तवत्सल शंकरः स्तोत्रं समर्पयामि अत निर्माल विसर्जनम् अरः ओम नमो भवाय च रुद्राय च नमः शर्वाय च पशुपते च नमः नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च उक्तशेषाय च नमः सहस्राक्षाय च साधन्मने च नमः गिरिजा च शिविविष्टाय च नमः मेरुष्टमे च सुमते च नमः ऋषिये च वर्षिये च नमः वामनाय च वृत्तिये च नमः रुद्राय च समृद्धिने च नमः अग्रीवताय च प्रथमाय च नमः आयुष्याय च शीघ्राय च नमः शीघ्राय च शीघ्राय च नमः ऊर्म्याय च सूत्याय च नमः सूत्याय च दीप्याय च अस्माच्च मे मृत्तिकाच्च मे गिरियच्च मे पर्वताच्च मे शिखताच्च मे वनस्पतच्च मे हिरण्यञ्च मे त्रिसच्च मे
श्यामंच में लो अंच में अग्निच में आपच में वीरदच्च में औषधियच्च में कृष्णपतंच में पशवारण्याच में यज्ञेन कल्पातां वित्तंच में भूतच्च में वसतिच्च में कर्मच में शक्तिच्च में अर्थच्च में इतिच्च में गतिच्च में इति पंचमोऽनुवाकाः। ओम श्री गुरुभ्यो नमः। आदिदेवतो प्रतिदेवतो सहिताय नमः। शरीकर्या स्थापयामि सद्यो जातमन्त्रेण शुद्धोदकेन स्थापयामि तन्नो रुद्र प्रचोदयात्। श्री गुरुभ्यो नमः। आदिदेवतो प्रतिदेवतो सहिताय नमः। शुद्धोदकेन स्थापयामि अधः ओम गन्धद्वारां दुरादुर्शां नित्यपुष्टं करिष्ये ऐश्वर्यं सर्वभूतानां साम्योपक्वये श्रियं गन्धलेपनं समर्पयामि कुङ्कुमं काञ्चनं दिव्यं कामिनी कानसम्भवां कुङ्कुमेनार्चितं गृहाणपरमेश्वरीं कुङ्कुमं समर्पयामि वेदविद परिमलभद्रपुष्पाणि समर्पयामि वनस्पतिरसोपेतं गन्धाद्योरुपोत्तमाग्रे सर्वदेवानां धूपोऽयं प्रदुष्यतां धूपं समर्पयामि आवाहयामि स्थापयामि पूजां करिष्ये नैवेद्यं घटरसोपेतं नानाभक्षसमन्वितं करिष्येरघुवेदेतं नैवेद्यं कुर्वेतां नैवेद्यं निवेदयामि नैवेद्यान्तरपानीयं समर्पयामि भोग्यफलसमायुक्तं नागवैलोकरहितं कर्पूरजनसंयुक्तं ताम्बूलं समर्पयामि हिरण्यगर्भगर्भस्थं हेमबीजैवावसम् अनन्तं नकरसं मदर्थं चित्रैच्छमे सुवर्णरत्नां समर्पयामि करुणादिनन्तरपानीयं समर्पयामि आचमनीं समर्पयामि आरोग्यं समर्पयामि नमस्कारं करोमि आराशंभो महादेवां विरूपाक्ष त्रिलोचनां दया सिंधो दीनबंधो रक्ष रक्ष महेश्वरः माया समुद्रपतितो अनंत कलिशायं मामुद्रमहेशान भक्तवत्सल सिंहरः स्तोत्रं समर्पयामि अत निर्मल विसर्जनम्। ओम श्री गुरुभ्यो नमः। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकं यौवन्दनं वृक्षं वृक्षेयमामृतात्। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकं यौवन्दनं वृक्षं वृक्षेयमामृतात्। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकं यौवन्दनं वृक्षं वृक्षेयमामृतात्। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टि